ओम श्री गणेशाय नमः। श्री शिव महिम्ना स्तोत्रम् पुष्पदन्त उवाच। महिम्नः पारं ते विदुषो यद् सदृशी स्तुति ब्रह्मा दाति नामपि तदवसनास्थविगिरः अथावाच्यः सर्वः स्वमति परिणामावधि गृह्णन् ममापयेषः स्तोत्रेहर निरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोरथ दव्याविर्तया यं चकितमभिधते श्रुतिरपि स कस्य स्तोवतवयः कतिविधि गुणः कस्य विषयः पदे तव वाचिने पतति न मनः कस्य न वचः मधुस्फीता वाचः परमामृतं निर्मितवत अस्तव ब्रह्माण किं अगपि सुरगुरोर्विस्मय पदम् मम त्वेतां वाणी गुणकथन पुण्येत भवतः पुनामित्यर्थे अस्मिन् पुरमाथन बुद्धिर्वसिता तवैश्वर्यं यत्तज्जगूद दूदयरछा प्रलयकृता त्रविवस्तु वयस्तं त्रिश्रीषु गुणाभिभिन्नासु तनुषु अभवयानामस्मिन् वरदरमणीयामरमयीम् विहन्तुं वयाक्रोशिं विदधत इहैके जडधियः किमिहा किङ्कायः स खलु किमुपाय श्रीभुवनं किमाधारो धाता सृजति किमुपादान इति च अत्कर्यश्रवे तवयनावसरदुःस्थो हतधियः कुतर्कोऽयं काञ्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किं वयवन्तो अपि जगतामधिष्ठातारं किं भवविधिरनार्दित्य भवति अनीशो वा कुयार्द भुवन जननिकः परिकरो यतो मन्दास्त्वां प्रत्यमरवरा संसेरता इमे त्रयी साङ्ख्यं योगः पशुपतिमतम् ओमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च सूचिना वैत्रीत्र्याद्रिजुकुटुटिलनानामपथजुषां नृणामेको गम्यशवमसि पयसामर्णव इव महोक्षा खट्वाङ्गं परशुरजिनं भस्मं फणिनः कपालं चेति यतव वरद तन्त्रोपकरणम् सुरास्तां तामृदिं दधति तु भवद भूप्रणीतां न हिम स्वात्माराम विषय मृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकल परस्त्वध्रुवमिदं परो धर्वये जगदि गदति वैश्विषये समस्ते पयेत्मिशन पुरत्मथन् तैतीर्षमिव इव स्तुवचिन्नहेमि तमां न खलु ननु दृष्टा मुखरता तवैश्वर्यं यत्ना दधु परिविरञ्चि हरिरधः परीक्षेन्तु यातवनलमनिलस्कन्धवपुषः ततो भक्ति श्रद्धा भर गुरु गिर्नदभयाम गिरीशयत स्वयं तस्थे ताभयाम तव किमनुवीर्तिनं फलति
अयतनादापाद्य त्रिभुवनमवैरवत किरं दशायो यद् बाहुना भृत रनकण्डूपरवसान शिरः पद्मश्रेणी रचित चरणाभोरुह बले स्थिरायास्तवब्ध भक्ति श्रीपुरहर विस्फूर्जितमिदम् अमुष्य तव तसेवा समधिगत सराम भुजवनं बलाकैलासे अपि त्वदधिवसतो विक्रमयतः अलभया पाताले पयलचलिताङ्गुष्ठशिरसि प्रतिष्ठा तवयासिद धूर्वमुपचितो मुहाति खलः यदृद्धिं तु सूत्रा मनोवरद परमोच्चैरपि सतमी मधश्चके बाणः परिजन विधेय श्रीभुवनः न तचिन्त्रं तस्मिन् वरीवसितरी तव चरणयो न कस्यापयूनतये भवति शिरस्तवयन्तवनति आकाण्ड ब्रह्माण्ड क्षय चकित देवासुर कृपा विधेयस्यासीध श्रीनयन विषम सहस्रवतः सकल्पमास कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि सलाध्यो भुवन भय भंग वयसनिनः असिद्धार्थनैव कवचिदपि सदेवासुर नरे निर्वन्तते नित्यं जगति जयनु यस्य विशिखाः स पश्यनि सह त्वामेतरसुर साधारण भूत अस्मरः स्मृतवया ते मानहि वसि सुपथ्यः परिभवः महीपादाघातदवर्जति सहसा संशय पदं विष्णु भारमयद भुज परिघरुग्न ग्रहणं मुहूर्तोदरस्य थम् यातयन वृत्त जटा ताडित टटा जगद्रक्षाय तव नटसी ननु वामयेव विभूता वियदव्याप्ति तारागण गृणीत फेनोदमगमरुचिः परिवारो वारां च या वृषतलघृषिदृष्टा शिरसीते जगद्द्वीपाकारं जलधिवलयं तेन कृतमितैनेनैनोनयं धृतमहिं दिव्यं तव वपुः रथः चूर्णीयन्ता सतघृतीन्दगेन्द्रो धनुरथो रथाङ्गे चन्द्राक्रो रथचरणपाणि सर इति दिदचोस्ते कोऽयं त्रिपुरत्रिनमाडम्बर विधि विधये क्रीडन्नतयो न खलु परतन्त्रः प्रभुधियः हरिस्ते सहस्रं कमलबलिमाधाय पदयो यर्देकोने तस्मिन् जमुदरने त्रिकमलम् ततो भक्तयुद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षाय त्रिपुरहर जागृति जगताम् क्रतुसुप्ते जागृतवसमि फलयोगे क्रतुमतामवक्व कर्म प्रधवस्तवं फलति पुरुषाराधनामृते अत सत्त्वां सम्प्रेक्षय कर्तु सुफलदान प्रतिभुवनं श्रुतो श्रद्धां बद्धवा कृतपरिकरः कर्मसु जनः क्रियादक्षो दक्ष क्रतुपरिधिस्तनुभृताम ऋषिसिनामात्वरिजयं शरणद
सदस्यासुरगणाः तु भ्रंशस्त्वतः क्रतुफलविधानव्यसनिनो ध्रुवं क्रतुः श्रद्धा विदुर्माभिचारय हि मखः प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतामरीरमयि सुमूर्ष्यस्या वपुषा धनुषा धनुष्पाणेर्तां दिवमपि सप्त्राकृतममुम अत्र सन्तन्तेऽधपि तयजति न मृगवयाधरभसः स्वालावण्यसंसा घृतधनुषमहाय तृणवयपुरः पलोष्टं दृष्ट्वा पूर्वमथनपुष्पायुधमपि यदि स्त्रेण देवो यमनिरतदेहाद्वघटनादवैति त्वामेदावत वरदा मुग्धा युवतयः शमशाने वेश्वाकीणां समहर पिशाचः सहस्रचराचिताभस्मलेपः अस्त्रगापीन्द्रिकटो निकरोऽपि परिकरः अमङ्गलं शीलं तव भवतु नमैवमखिलं तथापि स्मृतीनां वरदा परं मङ्गलमसि मनः पृथक्चित्ते सविधम वधायत मरुतः प्रसयाद्रोमाणः प्रमदसलिलोत्सिंहदृश यदा लोक्याल्दं हल्द इव निमज्जामृतमये ददत्यस्त्वं किमपि यमिनस्तकिल भवान् तव मर्कस्त्वं सोमत्वमसि पवनस्त्वं हूतवस्त्वमापस्त्वं व्योमत्वमु धरणीरात्मत्वमिति च परिच्छिन्नमेव वयति परिणता बिभ्रतु गिरमन इत्यस्तत्त्वं वयमिहं तु यत्त्वं न भवसि त्रयीं त्रिशो वृत्तीय श्रीभुवमनथो त्रिनपि सुरानकारधैर्यवर्णसिभिरभिदमधि तुर्यं ते धाम धवनिभिर्वरुन्धानमनुभिः समस्तं व्यस्तं त्वां शरणद गृह्णातयोमीति पदं भवः सर्वो रुद्रः पशुपतिरथोग्रः सह महास्तथा भीमेशानाविति यद्विधानाष्टकमिदम् अमूष्णमे प्रत्येकं परविचिरति देवः श्रुतिरपि प्रियास्मै धाम्ये प्रिविहित नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदेविष्ठाय च नमो नमः छोदिष्ठाय स्मरमष्ठिहाय च नमः नमो वष्ठिसाय त्रिनयन यविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिः सर्वाय च नमः बहुलरजसे विश्वतो पतो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जन्मुखकृते तत्सत्वोद्रिको मृडाय नमो नमः ब्रह्मसि पदे निःश्रेगुणे शिवाय नमो नमः कृष्ण परिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणासिमो लिंगी सस्वदृष्टि इति चकितमन्दीकृत्य मा भक्तिराद्वरद चरणे वस्ते वाक्यपुष्पोपहारम् असीता गिरीशं स्यात कञ्जलं सिन्धुपात्रे श्रुतरुवावरसखा लेखनी पत्रपूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं
तदपि तव गुणानामीशं पारं न याति असुरसूरमुनीन्द्र चिरत्यसेनु मौले ग्रथि गुणमहिर्मो निर्गुण्यसेश्वरस्य सकल गुण वरिष्ठः पुष्पदन्ताभिधानो रुचिर्मल्लग्रीवते स्त्रोत्रमेत चकार अहर हर नवाध्यं द्रुजटे अस्त्रोत्रमेत पठति परं भक्तया शुद्धचित्ता पुमानयः स भवति शिवलोके रुद्रतुल्यास्तथात्र प्रचुरतरधया धनायुः पुत्रवान् कृतिमांश्च महेशाना परो देवो महिग्नुना प्रस्तुति अघोरा न परो मन्त्रो नास्ति त्वं गुरो परं दीक्षां दानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिग्रस्त्वा पाठस्य क्लं नहन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौलेन्द्रे वदेवस्य दासः स गुरु निजमहिग्नो भ्रष्ट एवास्य रोषात् अस्त्वनमिदमकारिषि दिव्य दिव्यं महिम्ना सुरवर मुनि पूज्यं स्वर्गमोक्षये हेतु पठति यदि मनुष्ये प्राञ्जलिनिया नरचेतः वर्जति शिव समीपं किन्नरेस्तु यमानः अस्त्वनमिदमोघं पुष्पदन्त प्रणीतम् आस्मात्पदमिदं स्तोत्रं पुण्यं गन्धर्वभासितम् अनोप्यं मनोहारी शिवमीश्वरवर्णम् त्वं न जानामि कीदृशोऽसि महेश्वरः यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं पठे नरः सर्वपाप विनिर्मुक्तं शिवलोके महीयते। श्रीपुष्पदन्तमुख पंकज निर्गतेन स्तोत्रेण कल्बिसहरेण हरिप्रियेण कंठस्थितेन पठितेन समाहितेन सुप्रीणीतो भवति भूतपति महेशः इति एष्या वाङ्मयी पूजा श्रीमच्छकरपाद्योः अर्पिता तेन देवेश प्रियताम मे सदा शिवः इति श्री पुष्पदन्त विरचितं शिव श्री शिव महामणि स्तोत्रम संपूर्णम्।